नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषशास्त्रे योगविशेषः एव अहं चर्चां करोमि। अत्र योगविषये चतुर्ग्रहाणां योगविषयः एव अद्य अहं चर्चां नयामि। विगलसुभगो वाग्मी ह्रस्वो नृपसम्मदो मनुजः जातस्यादेकस्थैः रविशशिबुधभार्गवैः सहितैः। अत्र चतुर्ग्रह योगः के भवन्ति? अस्मिन् योगे सूर्य चन्द्र बुध शुक्रः एव आगच्छन्ति। येषां चतुर्णां ग्रहाणां योगे जातः नरः कीदृशः भवति? सः विकलः भवति, सः वैकल्यवान् भवति, अङ्गवैकल्ययुक्तः भवति। अस्य अङ्गपरिमितिः अस्ति इति सारः। विगता कला यस्मात् सः विकलः, अर्थात् सः अहं सूचितवान् खलु, सः अङ्गपरिमितियुक्तः भवति इत्यर्थः। पुनः सः सुभगः भवति, सः सौभाग्ययुक्तश्च भवति, पुनः सः ह्रस्वः भवति। ह्रस्वः इत्यस्य वामनकः, अतः वामनः इत्यर्थः। पुनः अस्य वाग्मी भवति, प्रशस्तः वाग् यस्य सः वाग्मी, सः सदसि वाग्मित्वेन सः प्रचोभते, अतः एव सः नृपसम्मतः भवति, नृपेण सम्मतः अथवा नृपैः सम्मतश्च भवति। सः राज्ञा पूजितः भवति, अस्य गुणाधिक्यात् राजा तम् अङ्गीकरिष्यति इत्यर्थः। पुनः ईदृशः मनुजः एव येषां चतुर्णां योगानां संयोगादि जायते इत्यर्थः। धन्यवादः।